शिवं बभूवते धनः याते रुद्र शिवा धनोरघोरा वामकायिने गिरिशन्दास्ते बिभर्ष्यस्तभे शिवे नवचसात्मा गिरिशाच्छा वदामसि अध्यवोचदधिभक्ता प्रथमो दैव्याभिषको असो यस्साम्रो अरुण उत बभ्रस्व मङ्गलः नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे जहनीगसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेथ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च सोत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ट्याय च भेण्याय च नमः सिघत्याय च प्रभाह्याय च ॐ गङ्गणपतये वरवरद सर्वजनं मे विषमानग स्वाहा स्वाहा लक्ष्मी गणपतये ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरद सर्वजनं मे विषमानग स्वाहा स्वाहा लक्ष्मी गणपतये नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वशमानग स्वाहा स्वाहा लक्ष्मी गणपतये नमः नक्षत्रमभिसम्बभूव श्रेष्ठो देवानां पृतनासु जिष्णुः निशान सर्वा अभयन्नो अस्तु तिष्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् माधेतान्वेषो अभयं गृणुतां सुवेदिगस्कपतगस्यामः स्वाहा श्रेष्ठो देवानां पृतनासु जिष्णुः दिशो न सर्वा अभयन्नो अस्तु ह्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् आधेदान्वेषो अभयं गृणुतां स्वेदिगस्कपतगस्कामः स्वाहा तिष्यन्नक्षत्रमभिसम्बभूव श्रेष्ठो देवानां पृतनासु जिष्णुः दिशो न सर्वा अभयन्नो अस्तु तिष्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् आधेतान्वेषो अभयं गृणुतां सुवीर्यस्कपतगस्कामः स्वाहा नक्षत्राधिष्ठानदेवताय बृहस्पतय इदन्न मम क्लीं ॐ श्रीं ॐ ऐं ॐ ह्रीं ॐ ग्लौं ॐ रं ॐ हं ॐ फट् आदित्याय सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः ॐ ॐ ॐ क्लीं ॐ श्रीं ॐ ऐं ॐ ह्रीं ॐ ग्लौं ॐ रं ॐ फट् ॐ स्वाहा ॐ भुवः ॐ भूः स्वाहा